पर्णवीदीयति अभिद्रोणान्यासनम् जेठदेवो विपाकृतो जिह्वराम् सिधावति पपमानो अदाभ्यः जेठदेवोऽपि पन्युभिः पपमानजताजुभिः हरिर्वाजायमृज्यते जेठ विश्वानिवार्यासूरो यन्निवसत्त्वभिः अपमानस्युषा सति येष देवो राचर्यति पपमानो दशस्यति आविष्क्रेणोदिवग्मनुम् येष विप्रैरभिष्टुतोपो देवो विगाहते दधद्वत्नानि दाशुषे येष दिवम् विधावति चुरोजाम् सिधारया अपमानकणीकृते येष दिवम् व्यासरत्तिरोजाम् च स्मृतः अपमानस्वध्वरः येन प्रत्नेन जन्मना देवो देवेभ्यः सुतः हरिः पवित्रे अर्हति येन वचनपूर्वम् रतो जज्ञानो जनजन्निषाः धारया भवते सुतः सनाजतो मयेषी च पवमानमहिश्रवाः अथा नो वस्य सकृति स नाज्योतिः स ना स्वा अर्विश्वाजरो मरोहरा अथा नो वस्य सकृति स नादक्षमुदक्रधुमपसो मृधोजिः अथा नो वस्य सकृति अवीरारः पुनीरनसो ममिन्द्राय पातवे अथा नो वस्य सकृति त्वम् सूर्येणाभजतवक्रत्वातबोधिभिः अथा नो वस्य सकृति तवक्रत्वातबोधिभिर्दोक्वस्य वसूर्यम् अथा नो वस्य सकृति अभ्यर्णस्वायुधसो मद्विवर्हसं रजम् अथा नो वस्य सकृति अभ्यार्णानवच्युतो दयम् समत्सुदासैः अथा नो वस्य सकृति त्वाम् यज्ञैरविवृधन् पवमानविधर्मणि अथा नो वस्य सकृति दयन्नश्चत्रमश्विनमिन्दो विश्वाजुमाभर अथा नो वस्य सकृति समिद्धो विश्वगस्वरिः पवमानो विराजति प्रेणन् मृढाकनिक्रदत् तनो न पात्पवमानशृङ्गेसि सा नो अर्षति अन्तरिक्षेण रारजत् ईलेन्यः पवमानो लयिर्विराजत् द्युमान् मधोर्धाराभिरोजसा वर्यः प्राचीनमोजसा पवमानस्तृणम् हरिः देवेषु देवैयते उदातैर्जिहते बृहद्वारो देवैर्हिरण्यैः अपमानेरसुष्टुताः शिल्पे बृहति महि पवमानो वृषण्यति न तोषासानदर्शते उहादेवानृचक्षसा होता रादेव्याहुवे पवमानयिन्द्रो वृषा भारती पवमानस्वरस्वतीरा महि इमन्ना यज्ञमागमन्तिस्रो देवीः सुपे सह त्वष्टारमग्रजाम् गोपाम् पुरो यावा नमाहुवे इन्दुरिन्द्रो वृषा हरिः पवमानः प्रजापतिः वनस्पतिम् पवमानमध्वासमम् दिशारया सहस्रवल्सम् हरिसम्भ्राजमानम् हिरण्ययम् विश्वे देवा स्वाहा कृतिम् पवमानस्यागत वायुर्बृहस्पतिस्वोर्जोऽग्निरिन्द्रः सजोषसः मन्द्रया सोमधारजा वृषा भवस्वदेवयोः अव्योमारेष्वस्मयोः
अभिद्यम् मद्यम् मदमिन्द्रमिन्द्रजिक्षरा अभिवाजिनो अर्वतः अभिद्यम् भूर्यम् मदम् सुभानो अर्षपवित्रा अभिवादमुतस्रवाः अनद्रत्रासैन्द्रभावो न प्रपदासरन् पुनाना इन्द्रमासत यमत्यमिव वाजिनम् व्रजन्ति योष नोदस मने क्रीडन् तमत्याभिम् अङ्गोभिर्मृषनम्रसंमताय देववीतये श्रुतम्भराय संसृज देवो देवाय धारयेन्द्राय पवते सुतः अयोजदस्य दीपजत् आत्मा यज्ञस्य रंश्याणः पावते सुतः रत्नम् निपादिकाव्यम् देवापूरामहिन्द्रयुर्मदम् वदिष्ठभीतये गुहासिद्धशिषे गिराः असृग्रमिन्दवः पथा धर्मम् मृतस्य सुश्रियाः इदाना अस्य योजनम् तथा रामध्वो अग्रियो महीरपो विगाहते हविर्हविष्वन्द्याः प्रयुजो वाचो अग्रियो वृषावचक्रदध्वने सद्वाभिसद्यो अध्वरः अर्यत्काव्या कविर्नृम्णावसा नो अर्षति स्वर्वाजीशीषासति पवमानो अभिस्पृधो विशो राजेव सीदति यदि वृण्वन्ति वेधसाः अव्यो वाले परिप्रियो हरिर्वनेषु सीदति रेभो वानुष्यते मती समाजमिन्द्रमश्विना साकम् मदेन गच्छति रणायो अस्य धर्मभिः आ मित्रावरुणाभगम् मद्वः पवन्त भूर्मजाः निदाना अस्य सक्मभिः अस्मभ्यम् रोदसीरयम् मध्वो वाजस्य सातये श्रवो वसूनि सञ्जीतम् एते सोमा अभिप्रियमिन्द्रस्य काममक्षरम् अर्धम् अस्य वीर्यम् पुनानासश्च मोषधो गच्छन्तो वाजुमश्विना तेनोधान्तु सुवीर्यम् इन्द्रश्च सोमराधसे पुनानो हार्दि चोदय ऋतस्य योनिवासनम् ब्रजन्ति द्वादश क्षिपो हिन्वन्ति सप्तधीतजाः अनुविप्रा अमादिषुः देवेभ्यस्त्वामुदायकम् श्रीजानमति मेष्याः सङ्गोभिर्वासयामसि पुराणः कलशेष्वावस्त्राण्यऋषो हरिः परिगव्यान्यव्यत मघो न आपवस्वनो जहि विश्वापद्विषाः इन्दो सखायमावीश वृष्टिम् दिवः परिस्रवद्युम्नम् पृथिव्या अधि सो न सोमभृत्सुधाः त्रिचक्षसन्त्वा वयमिन्द्रवीरम् स्वर्विदम् भक्षेमहि प्रजामिषम् परिप्रिया दिवः कविर्वजांसि नप्योषितः सुपानो याजिकविक्रतुः प्रक्षयाय पन्यासेदनाय जुष्टोः अद्रुहेः वेत्यर्षदनिष्ठया ससोरर्मातरासु चर्जातो जाते अरोचयत् महान्महीर्तावृथा स सप्तधीतिभिर्हितो नद्यो अजिन्वदद्रुहाः जाये गमक्षीवाभृदुः ता अभिसन्तमस्त्रेतम् महे युवा न मादधुः इन्दोमिन्द्रतव व्रते अभिवन्निरमत्यः सप्तपस्य दिवावहिः कृविर्देवैरतर्पयत् अवाकल्पेषु नः पुमस्तमांसि सोमयोध्या तानि पुनानजङ्घनः
नूनम् यसेन वीयसे सूक्ताय साधयापदः रत्नवद्रोजयारुजाः पपमानमहिश्रभोगामश्वम् राशिवीरवत् सरा मेधां सरा स्वाहा स्वारसोरसायुवार्वन्तोरस्रवस्यवाः सोमासो राजयक्रमः इन्द्रासोरथायिवदधन् विरेगभस्योः भरासकारिणामिव राजानो न प्रशस्तभिः सोमासो गोभिरञ्जते यज्ञो न सप्तधातृभिः परीषु बाणास इन्द भोमदाय बर्हणा गिरा सुता अर्षन्ति धारया आपानासो विवस्वतो जनम् तपुषसो भरम् सूरान्नम् विसंवदे अपद्वारा मदीनाम् रत्नारिन्वन्ति कारवाः कृष्णो हरस आजवाः समीचीनास आसते होतारः सप्तकामयः पदमेकस्य बिभ्रतः नाभानाभिन्न आददे चक्षुश्चित्सूर्ये सजा हरेरपद्यमादूहे अभिप्रिया दिवस्पदमध्वर्युभिर्गुहाहितम् सूरः पश्यति चक्षसा श्रीगायता नरः पवमानायेन्द्रवे अभिदेवाङ्गियक्षते अभिदेवधूनावयो सर्वानो अशिश्रयुः देवम् देवाय देवयु स नः पवस्वसङ्गभे सञ्जनाय समर्वते सम्राजन्नोषधीभ्यः नभ्रवेणुस्वतवसेरुणाय दिविस्पृशे सोमाय घातमर्चत हस्तच्युतेभिरद्रिभिः सुतम् सोमम् पुनीतन मधावाधावता मधु नमसेदुपसीदतदध्ने दभिश्रीणीतन इन्दुमिन्द्रे दधातन अमित्रः वितर्षणिः पवस्व सोमसङ्गवे देवेभ्यो अनुकामकृत् इन्द्राय सोमपात वेमदाय परीषिच्यसे मनश्चिन्मनसस्पतिः पवमानसुवीर्यम् रयिम् सोमरिणीहिनः इन्दविन्द्रेणो युजा सोमा अर्ग्रमिन्दवः सुतारितस्य सादने इन्द्राय मधूमत्तमाः अभिविप्रा अनूषदकावो वत्सम् न मातरः इन्द्रम् सोमस्य पीतये मदच्चुक्षे दिशादने सिन्धोरूर्मा विपश्चित् सोमो गौरी अधिश्रुतः दिवो नाभाविचक्षणो यो भारे महीयते सोमो यः सुक्रतुः कविः यः सोमः कलशेष्वान्तः पवित्र आहीतः समिन्दुः परीषस्वजे प्रवाचमिन्दुरिष्यति समुद्रस्याधिविष्टपि जिह्नन् कोशम् मधुस्तुतम् नित्यस्तोत्रो वनस्पतिर्धीनामन्तस्य वद्दुघाः इन्वानो वानुषा युगा अभिप्रिया दिवस्पदा सोमो हिन्वानो अर्हति विप्रस्य धाराया कविः आपवमानधारय रजम् सहस्रवर्चसम् अस्मे इन्दो स्वाभुवम् भद्रम् नो अभिवादयमनाः ओ हरिः ओ सोमः पुनानो अर्हति सहस्रधारो अत्यभिः वायोरिन्द्रस्य निष्कृतम् अपमानवस्य गोविप्रमभिप्रगायत
सुष्वानम् देववीतये अपमम् देवाजसातये सोमाः सहस्रवाजसः गृणाना देववीतये उत नो वाजसातये पवस्व बृहतीर्षाः युमदिन्दो सुवीर्यम् तेन सहस्रणम् रजम् पवन्तामा सुवीर्यम् सुवाना देवा स इन्दवः अत्या हि यानानहेद्रभिरसृघ्नम् वाजसातये विवारमव्यमासवाः वास्रार्षन्दीन्दवोभिवत्सम् न धेनवः धन्विरेकभस्योः दुष्ट इन्द्राय मत्सरः पवमानगनिक्रदत् विश्वा अभद्विषो जहि अभघ्नन्तो अराम्नः पवमानाः स्वदृशाः यो नामृतस्य सीदत परिप्राशिष्टदकविः सिन्धोरूर्मावधिसृतः कारम् बिभ्रत्पुरुस्पृहम् विराजधीसबन्धवः पञ्चव्राता अपश्यवाः परिष्कृण्वन्ति धर्मसिम् आदस्य सुष्मिनो रसे विश्वे देवा मत्सत यदि गोभिर्वसायते निर्णानो विधावधिजहच्छर्याणि तान् वा अत्रा सञ्जिघ्नते युजा नप्तीधर्यो विवस्वतः शुभ्रो नमा मृजे युवा गाः कृण्वानो न निर्निजम् अजिश्रतीतिरश्चता गव्याजि गात्यन्या मव्यमीयद्धियम् विदे अभिक्षिपः समग्मतमर्जयम् तीरिषस्पतिम् पृष्ठालभ्रतपाजिनाः परिदिव्यानि मर्मे सद्विश्वानि सोमपार्थिवा वसूर्याह्यस्मयोः देशधिया जात्यन्यासूरो रथेभिरासुभिः गच्छन्निन्द्रस्य निष्कृतम् येष पुरुधीयाजते बृहते देवतादये यत्रामृता दासते एष हितो विनीयते दशुभ्रवतापथा यदि तुञ्जन्ति भूर्णयः एष शृङ्गारि दोधो वच्छसीदे योच्यो ओ नृभ्नादरानवोजसा एष रुक्मिभिरीयते वाजी शुभ्रेभिरं सुभिः पतिः सिन्धूनाम् भवन् एष पशूनिवृद्धनापरुषाय इमाहति अवसादेषु गच्छति एतम् रेजन्ति मध्यमुपद्रोणेष्वाजवाः चक्राणम् बहीरिषाः एतमुच्यन्तसक्षिपो भृजन्ति सप्तधीतजाः स्वायुधम् मलिन्दमम् रते सोतारभोण्यो ओरसंवदा जघृष्वाजे सर्गो न तत्येतसः तत्त्वा दक्षस्य रथ्यमपोपसा नमन्दसा घोरामन्वेषु सश्चिव अनप्तभत्सु दुष्टरम् सोमम् पवित्रासृज मुनीहीन्द्राय पातवे प्रभूनानस्य चेतसा सोमः पवित्रे अर्हति रत्वा सहस्तमासदत् रत्वा नमोभिरिन्द भगिन्द्र सोमासृक्षत महे भराय कारिणाः पुनानो रूपे अव्यजे विश्वा अर्डन् अभिस्विजाः सूरो न घोषो तिष्ठति दिवो न सानो विप्युषीधारा सुतस्य वेधसाः पवित्रे अर्षति त्वम् सोममिवस्ति दम्पना पुनान आयुषु
अव्यो वारम् विधावसि प्रणिम्नेने वसिन्धवो ग्रन्थो वृत्रादि भूर्णायः सोमाग्रमासवाः अभिसो वानास इन्द्रवो वृष्टयः पृथिवीमेव इन्द्रम् सोमासो अक्षरन् अर्त्योर्निर्मत्सरोमदः सोमः पवित्रे अर्षति यज्ञम् रक्षाम् दिलेभयोः आकलशेर्धावति पवित्रे परिषिच्यते उक्थैर्यज्ञेषु बद्धते अदित्री सोमरोचनारोहन्न भ्राजसे दिवम् यज्ञान् सोजन्नचोदयः विप्रा अनोषतमूर्धन् यज्ञस्य कारवाः तथा नाश्चक्षसि प्रियम् अमत्वा बालिरन्नरो दीभिर्विक्रा अवश्यमाः क्रियन्ति देवतादये मधोर्धा रामनुक्षर तीव्रस्वधस्तमासदः कारर्हृदाय वीतये परीशुभानो गिरिष्ठाः पवित्रे सोमो अक्षाः भयेषु सर्वधासि त्वम् विप्रस्त्वम् कविर्मधु प्रजातमन्धसः भयेषु सर्वधासि न भविष्ये सचोषसो देवासः प्रीतिमासद मदेषु सर्वधासि आयो विश्वानिवार्यापसो निहस्तयोर्दधे मदेषु सर्वधासि यजि मे रोदसि महीसं मातरे भदोहते मदेषु सर्वधासि हरिजो रोदसि उभे सद्यो वाजेभिरर्षति मदेषु सर्वधासि सुष्मीकलशेष्वा पुनानो अचिक्रदत् मदेषु सर्वधासि यत्सोमचित्रमुख्यम् दिव्यम् पार्थिवम् वसु तन्नः पुनान आभर इवम् ह्यस्तस्वर्पति इन्द्रश्च सोमगोपति ईशानाभिप्यतम् धियाः वृषा पुनान आयुषस्तनजन्नधि बर्हिषि हरिस्तान्यो निवासदत् अवावसन्दधीतयो वृषभस्याधिरेतसि सूनार्भत्सस्य मातराः पुनिद्रेषण्यम् देभ्यः पुनालो गर्भमादधत् याः शुक्रम् दुहते पजाः उपशिक्षापतस्तुषोऽभियसमाधेहि शत्रुषु अवमानविदारयम् निशत्रोस्वमवृष्ट्यम् निषुष्पम् निवयस्थिर दूरे वा सतो अन्धीवा प्रकविर्देववीतये व्योमारेभिरर्षति साह्वान् विश्वा अभिस्पृधाः सहिष्मा जरद्रभ्यावाजम् गोमन्दमिन्वति अवमानः सहस्रणम् परिविश्वानि चेतसा वृषसे पपसे मति सरस्वमस्रवो विदः अभ्यर्षबृहद्यसो भगवद्यो ध्रुवम् रयम् इषम् स्तोत्रभ्याभर त्वम् राजेव सुव्रतो किल सोमावीवेशिष पुरानो मन्ये अद्भुत सबन्धीरप्तु दुष्टरो भृज्यमानो गभस्त्योः सोमश्च मूषु सीदति क्रेलर्मघो नमम् भयः पवित्रम् सोमगच्छसि दधस्तोत्रे सुवीर्यम् एते धावन्तीन्दवः सोमा इन्द्राय कृष्णयः मत्सराः सर्विदाः प्रगण्डन्तो अभियुजस्तुष्पये वरिभोविदाः स्वयम् स्तोत्रे वा यस्कृताः
ृषाक्रेलन्दैन्दवस्सधस्त मध्ये गमित् सिन्धोरूर्माभ्यक्षरन् एते विश्वा निवार्यापवमाना सासत निदान सप्तयोरसे आस्मिन् विसङ्गमिन्दबोधधातावेन मादिशे यो अस्मभ्यमरा वा गवर्नरध्यन्नभम् दधाता केत मादिशे शुक्राः प्रवद्भवन्न सा एत भुत्ये अवीव सन्काष्टाम्बाजिनो अक्रत सतः प्रासारिषुर्मतिम् एते सोमास आस बोधसा इव प्रभाजिनः सर्गा सृष्टा हेषत एते माता जिवोरवः पर्जन्यस्येव वृष्टयाः अग्नेरेव भ्रमावृथा एते भूता विपश्चितः सोमासो दध्याशिरः इवाव्यानसुर्धियाः एते मृष्टा अमर्त्याश्रवां सोरसस्रवः इयक्षन्दः पथो रजाः एते भ्रष्टा निरोदसोर्विप्रयन्तोऽव्यानशुः उदेतमुत्तमम् रजाः तन्तुम् तन्वानमुत्तममनुप्रवत आसत उदेतमुत्तमायम् त्वम् सोममणिभ्यावसुगव्यानिधारयः कथम् तन्तुमधिक्रतः सोमा अदृग्रमासभोमधोर्मधस्य धारया अभिविश्वानिकाव्या अनुप्रत्नास आजवः पदन्नवीयो अक्रमुः सुचेजानन्दसूर्यम् आपवमाननोभरार्यो अदासुशोकयम् कृधि प्रजापतीरिषाः अभिसोमास आजवः पवन्ते मध्यम् मधुरम् अभिकोशम् मधुश्च्युतम् सोमो अर्षति धर्मशर्दधान इन्द्रियम् रसम् सुवीरो अभिसस्तिमाः इन्द्राय सोमपवसे देवेभ्यः स धमाद्याः इन्द्रो वाजम् सृषासि अस्य पीत्वा मदानामिन्द्रो वृत्राण्यप्रति जघन जघनच्चनो प्रसोमासो अधन्विषुः पवमाना स इन्द्रवः श्रीनानात्सुमृञ्जत अभिकावो अधन्विषुरापो न प्रपता यतीः पुराणा इन्द्रमासत प्रपवमानधन्वसि सोमेन्द्राय पातवे त्रिभिर्यतो विनीयसे त्वम् सोमनृमादनः पवस्वचर्षणी सहे तस्निर्यो अनुमात्याः इन्दो यदद्रिभिः सुतः पवित्रम् परिधावसि अरविन्द्रस्य धाम्ने पवस्वरत्र हन्त मोक्षेभिरनुमाद्याः शुचिः पावको अद्भूतः शुचिः पावकमुच्यते सोमस्वतस्य मध्वाः देवावीरघनम् सः पवस्वलक्षसाधनो देवेभ्यः पीतये हरे मरुद्भ्यो वायवे मदाः पवमानधियाहितो ओभियोनिम् कनिक्रदत् धर्मानामायुमावीश सम् देवैः सोमते वृषानविर्यो नावधिप्रियः वृत्रः देववीतमः विश्वारूपाण्या विषन्पूनानो यादिहर्यतः यत्रामृता सासते अरुणो जनयङ्गिरस्तोमः पपत आजुषग् इन्द्रम् गच्छन् कविक्रतुः आपवस्वमतिन्दम पवित्रम् धाराजाकवे अर्कस्य योनिमासदम्
समृक्षन्तपाजिनमुपस्थे अधीतेरधि त्रासो अन्याधिया सङ्गावो अभ्यनूरदसहस्रधारमक्षीतम् इन्दुम् धत्तारमादिवः तम् मेधाम् मेधयाख्यन्पवमानमधिद्यवि धर्मसिम्भूरिधायसम् तमह्यन्भुरिजोऽर्धिया सम्वसानम् विवस्वतः पतिम् वाचो अदाभ्यम् तम् सानावधिजामजो हरिम् हिन्वन्त्यद्रिभिः हर्यतम् भूरि चक्षसम् तम् वा हिन्वन्ति वेधसः पवमानगिरावृधम् इन्दमिन्द्राय मत्सरम् एषकविरभिष्टूतः पवित्रे अधीतोऽसते पुराणोऽघ्नन्नपसृताः एष इन्द्राय वायवे स्वर्ग्यत्परिषिच्यते पवित्रे दक्षसाधनः एषर्विणीयते दिवो मूर्धा मृषा सुतः सोमोपनेषु विश्वभिः एष गव्युरचिक्रतत्पवमानो हिरण्ययोः इन्दः सत्राजिनस्कृतः एष सूर्ये रहासते पवमानो अधिद्यपि पवित्रे मत्सरो मदाः एष सृष्ट्यधिष्यदन्तरिक्षे वृषा हरिः पुनानयिन्दुरिन्द्रमा एष वाजीहितो नृभिर्विश्वमिन्मनसस्पतिः अव्योवारम् विधारति एष पवित्रे अक्षरत्सोमो देवेभ्यः सुतः विश्वाधामान्याभिसन् एष देवः सुभाजते धियो नाममत्यः वृत्रः देववीतमः एष वृषा कणिक्रतद्रसभिर्जामिभिर्यतः अभिद्रोणायुधावति एष सूर्यमरोचयत्पवमानो विचर्षणिः विश्वाधामानि विश्ववित् एष सुष्मदाभ्यः सोमः पुनानो अर्षति देवावीरघसं सह प्रास्य धारा अक्षरम् वृष्टः सुतस्यौजसा देवाभूषतः सत्यम् व्रजन्ति वेधसो गृणन्तः कारवो गिरा ज्योतिर्जज्ञानमुख्यम् सुषहा सोमतानि ते पुनानाय प्रभूवसो वर्धा समुद्रमुख्यम् विश्वावसूनि सञ्जयन्वस्व सोमधारया द्वेषांसि सध्यग् रक्षासु नो अरर्षस्वनात्समस्य कस्यचित् निजो यत्र मुमुत्स्महे येन्दो पार्थिवम् रयम् दिव्यम् पवस्वधाराया युमन्ताम् सूक्ष्ममाभर रधारा अस्य सूक्ष्मिनो वृथा पवित्रे अक्षरन् पुनानो वाच विश्वति इन्दर्हि यानः सोत्रभिर्मृज्यमानः कनिक्रदत् इयर्ति भग्निमिन्द्रियम् आनः सुष्मम् दृशाह्यम् वीरवन्तम् पुरःस्पृहम् भवस्व सोमधारया प्रसोमो अधिधारया पवमानो अशिष्यदत् अभिद्रोणान्यासदम् अप्सत्तामधूमत्तमम् हरिम् हिन्वन्त्यद्रिभिः इन्दमिन्द्राय पीतये सुनोतामधूमत्तमम् सोममिन्द्राय भद्रिणे चारुम् श्रद्धाय मत्सरम् प्रसोमा स्वाध्या पवमानासो अक्रमुः ऋजिम् गृह्णन्ति चेतनम् दिवस्पृथिव्याधिभवेन्दोद्युम् न वर्धनः भवाजानाम् पतिः तुभ्यम् वाता अभिप्रियस्तुभ्यमर्षन्ति सिन्धवः सोमवर्धन्ति ते महाः आप्याय
स्वसमेदुते विश्वतस्वभवृत्यम् भवाजस्तदम् गजे तुभ्यम् गावो घृतम् पजो बभ्रो दुदुःख्रे अक्षीतम् परिषक्षे अधिसानवि स्वायुधस्य ते सतो भुवानस्य पते भयम् इन्दो सखित्वमुष्मसि रसो मा सोमदच्युतस्रपासे नो मघोराः सुताविदधे अक्रमुः आदीन्द्रदस्य योष नो हरिम् हिन्वन्त्यद्रिभिः इन्दुमिन्द्राय पीतये आदीम् हंसो यथा गणम् विश्वस्यावीव सन्मतिम् अत्यो न गोभिरज्यते भेषो मामचाकसंभृगो न दत्तो अर्षसि सीदम् हृदस्य यो निमा अभिगावो अनूषतयोषाचारमिव प्रियम् अगन्नाजिम् यथा हितम् हस्ते देहि द्युमद्यसो भगवद्भ्यश्च मह्यम् च सनिम् मेधामुतस्रवाः रसो मासोऽपि कश्चि गोपान्नयम् चोर्मयाः मनानि महिषा जीव अभिद्रोणानि बभ्रवः शुक्रारुतस्य धाराया वाजङ्गो मन्दमक्षरम् सुता इन्द्राय वाजवे वरुणाय मरुद्भ्याः सोमा अर्षन्ति विष्णवे इस्रो वाच उदीरते गावो विमन्ति धेनवाः हरिरेति कलिक्रदति अभिब्रह्मीरनुषदजग्मीर्हृदस्य मातराः मर्मज्जन्ते दिवशिशुम् रायस्य मुद्रां चतुरोऽस्मभ्यम् सोम विश्वदाः आपावस्वदहस्रिणाः प्रसो बाणो धारा जातनेन्दर्हिन् बाणो अर्षति ऋजदृढाव्योजसा सुत इन्द्राय वाजवे वरुणाय मरुध्याः सोमो अर्षति विष्णावे वृषाणम् वृषाभिर्जतम् सम्बन्धि सोमद्रीभिः दुहन्ति षट्मानापजाः भुवत्कृतस्तमर्जो भुवदिन्द्राय मत्सरः संरोमैरज्यते हरिः अभिवृतस्य विष्टवम् दुहते वृष्णीमातरः चारुप्रियतामम् हरिः समे नमः क्रोधा इमागिरो अर्षन्ति सश्रुताः धेनोर्भास्रो अविवसत् आनः पवस्वधारयापवमानरजम् पृथम् दयाज्योतिर्विदासीनः इन्दो समुद्रमीक्षय पवस्व विश्वमेजय राजो धर्ता नवोजसा त्वया वीरेण वीरमोभिष्यापमृतम् यतः क्षरारो अभिवार्यम् प्रवाजमिन्दोरिष्टदिशिषा सन्वाजसा ऋषीः प्रतावेदान आयुधा तङ्गेर्भिर्वाजमेङ्खयम् पूनानम् वासयामसि सोमञ्जनस्य गोपातिम् विश्वो यस्य भ्रतेजनो दाधारधर्मनस्पतेः पुनानस्य प्रभुवासोः असर्जिरथ्यो यथा पवित्रे शम्भोः सुतः काष्मन्वादीन्यक्रमीत् समह्नः स्वमजाग्रेभ्यः पवस्वदेव वीरति अभिकोशम् मधुस्तुतम् स नो ज्योतिम् त्रिपूर्यपवमानविरोचय रत्ने दक्षाय नो हि नु शुम्भमानरितायुभिर्भज्यमानोगभस्त्योः पवदेवारे अव्यये स विश्वादासुषेव सुसोमो दिव्यानि पार्थिव पवतामान्तरिक्ष्या आदिवस्पृष्टमस्वयुर्गव्ययः सोमरोहसि वीरजुः स वसस्पते स
सीतये वृषा सोम पवित्रे अर्हति विघ्नं रक्षांसि देवयोः स पवित्रे विलक्षणो हरिरर्हति धन्वसिः अभियोनिं कलिक्रदत् स बाजीरोचनादिवः पवमानो विधावति रक्षोहावारमव्ययम् स कृतस्याधिपवमानो अरोचयत् यामिभिः सूर्यम् सह स वृत्रः वृषा सुतो वारिवो विददाभ्यः सोमो वाजाविवासरत् स देवः कविनेषितो ओभिद्रोणानिधावति इन्दुरिन्द्राय मङ्गना एषभुस्य वृषारथो व्योवारेभिरर्षति गच्छन्वाजम् सहस्रणम् एतम् धृतस्य जोष नो हरिम् यन्पञ्चद्रिभिः इन्दुमिन्द्राय पीतये एतम् यम् हरितोदशमर्भज्यन्ते अपश्युपाः याभिर्मदाय शुम्भते एकस्य मानुषीष्वासेनो न भिक्षुषीदति गच्छन् जारो न जोषितम् एकस्य मध्योरसो वचष्टे दिवशिशुः ययम् दुर्वारमावीशत् एकस्य पीतये सुतो हरिरर्षति धन्वसिः क्रन्दन्योनिमभिप्रियम् आसुरर्षन्मते परिप्रियेण धाम्ना यत्र देवादिब्रवन् परिष्कृण्वन्निष्कृतम् जनाय जातजन्निषाः वृष्टिम् दिवः परिस्रव सुतयेति पवित्र आद्विषिन्दधा नवोजसा विचक्षा नो विरोचयन् अयम् सयो दिवस्परिरभुजामा पवित्रा सिन्धोरूर्वाव्यक्षरत् आविवासन्वरावतो अथो अर्वावतः सुतः इन्द्राय शिच्यते मधु समीचीना दोषद हरिम् यन्वञ्चद्रिभिः यो नावृतस्यासीदत पुनानो अक्रमीदभिविश्वामिधो वितर्षणिः शुम्भन्ति विप्रम् धीतिभिः आयोनि मरुणोरोहद्गमलिन्द्रम् मृषा सुतः ध्रुवे सदासि सीदसि नूनो रयम् महामिन्दोऽस्मभ्यम् सोम विश्वदाः आपवस्वदहस्रणम् विश्वासोमपवमानद्युम्नानीन्दवाभर विदासहस्रिणीरुषाः स नः पुनान आभररयम् स्तोत्रे सुवीर्यम् जनितुर्वर्धया गिराः पुनानयन्दवाभर सोमद्विवर्हसं रयम् वृणन्निन्दो न मुख्यम् प्रजेरावो न भूर्नायस्त्वेरा अयासो अक्रमः ग्रन्थः कृष्णामपत्पचम् सुविदस्य मनामहे दिशेदुम् दुराव्यम् साह्वाम् सोदस्योमम् व्रतम् शृण्वे विष्टेरेव स्वनः पवमानस्य सुष्मिनाः चलनम् जलिद्विजो दिवि आपस्वमहीमिषङ्गोमरिन्दो हिरण्यवत् अश्वावद्वाजावत्सुतः सपास्वहिरोदसीर्णूर्यो न रश्मिभिः परेणश्चाधाराया सोमविश्वदाः सदा रसेवाभिष्टवम् जनयन् रोचनायोजयन् नप्सु सूर्यम् वसानोगा अपोहरिः देवप्रत्नेन मन्माना देवो देवेभ्यस्परि धारया भवते सुतः बालधानाय पूर्वदेवम् देवाय साधये सोमाः सहस्रपादसः दुगानः प्रत्नमित्तयः परिक्षे परिषिच्यते
क्रंदन देवाजीजनत अभिविश्वाजावृधा सोम पुनानो अर्षति गोमन्न सोम वीरवस्वाजवत्सु पवस्वीरा जो अद्यैव मृज्यते गोभिर्मदायर्यतः तङ्गेभिर्वासयामसि तन्नो विश्वामस्युभोगिरशृम्भन्ति पूर्वधा इन्दुमिन्द्राय पीतये पुनानो यादिहर्यतः सोमो गेर्भिः परिष्कृतः विप्रस्य मेध्यादिधेः अपमानविदायमस्मभ्यम् सोमसुश्रियम् इन्दो सहस्रभद्रसम् इन्दुरज्ञोरवाजसृक्कणिक्रन्ति पवित्रा यदक्षारदीदेवयोः अपस्वाजसादये विप्रस्य गृणतो वृधे सोमरास्वसुवीर्यम् भद्रम् नो अभिवादयमनाः।